व्रतः धृतव्रतो वारुणम् धृतव्रत इति धृतव्रतः वारुणमसि असि शंयोर्देवानाम् शंयोरिति शंयोः देवानागुं सख्यान्मा देवानामपसः अपसश्चित्स्महि चित्स्मह्यापतये आपतये त्वा आपतय इत्यापतये त्वा गृह्णामि परिपतये परिपतये त्वा परिपतय इति परिपतये त्वा गृह्णामि शनोनत्रे तनोनत्रे त्वा तनोनत्र इति तनोनत्रे त्वा गृह्णामि शाक्वराय त्वा गृह्णामि शक्मन्नोजिष्ठाय त्वा गृह्णाम्यनाधृष्टम् अनाधृष्टमसि अनाधृष्टमित्यनाधृष्टम् अस्य अनाधृष्यम् देवानाम् अनाधृष्यमित्यनाधृष्यम् देवानामोजः ओजोऽभिषस्तिपाः अभिषस्तिपा अनभिषस्तेऽन्यम् अभिषस्तिपा इत्यभिषस्तिपाः अनभिषस्तेऽन्यमनु अनभिषस्तेऽन्यमित्यनभिषस्तेऽन्यम् अनुमे दीक्षापतिः दीक्षापतिर्मन्यताम् दीक्षापतिरिति दीक्षापतिः मन्यतामनु अनुतपः तपस्तपस्पतिः तपस्पतिरञ्जसा तपस्पतिरिति तपः पतिः अञ्जसा उपगेशम् गेशगुं सुविते माधाः धा इति धाः अगुंशुरगुंशुस्ते अगुंशुरगुंशुरित्यगुंशुः अगुंशुः ते देव सोमा आप्यायतामिन्द्रायैकधनविदे एकधनविद एकधनविद इत्येकधनविदे तुभ्यमिन्द्रः इन्द्रप्यायतामा त्वमिन्द्राय प्यायस्व आप्यायय सखीन् संज्ञा मेधया स्वस्ति ते देव सोमसुत्यामशीय अशीयेष्टः एष्टा राजः प्रेषे इषे भगायर्तम् ऋतवादिभ्यो नमः ऋतवादिभ्य इत्यृतवादिभ्यः नमो दिवे नमः पृथिव्या अग्ने प्रतपते त्वम् व्रतानाम्
व्रतपतिरसि व्रतपतिरिति व्रतपतिः असि या मम तनूः तनूरेषा एषा सा त्वयि या तव तनूः तनूरियम् इयं सा मयि सह नौ व्रतपत इति व्रतपते व्रतिनोर्व्रतानि या ते अग्ने रुद्रिया तनोस्तया नः पाहि तस्यास्ते ते स्वाहा या ते अग्नेयाशया अयाशयेत्ययाशया रजाशया रजाशयेति रजाशया हराशया हराशयेति हराशया तनोर्वरिष्ठा गक्वरेष्ठेति गक्वरेष्ठा उग्रं वचो अपावधीं द्वेषं वचो अपावधीं स्वाहेति स्वाहा वित्तायनी वित्तायनीति वित्तायनी मेसि असि तिक्तायनी मे तिक्तायनीति तिक्तायनी मेसि अस्य व्यथिदं विदेरग्निः अग्निर्नभः नभो नामाग्ने अंगिरः अंगिरो यः अस्यां पृथिव्यामसि अस्यायुषा नाम्ना यत्ते अनाधृष्टं नाम अनाधृष्टमित्यनाधृष्टं नाम यज्ञियं तेन त्वा आदधे अग्ने अंगिरो यः यो तृतीयस्यां पृथिव्यामसि अस्यायुषा नाम्ना एहि यत्ते अनाधृष्टं नाम अनाधृष्टमित्यनाधृष्टं नाम यज्ञियं तेन त्वा आदधे सिगुंहेरसि असि महिषीरसि अस्युरुप्रथस्वोरुते यज्ञपतिः प्रथताम् यज्ञपतिरिति यज्ञपतिः प्रथतान्वचम् ध्रुवासि असि देवेभ्यः शुन्धस्व देवेभ्यः शुम्भस्वेन्द्रघोषः इन्द्रघोषस्त्वा इन्द्रघोष इतीन्द्रघोषः वसुभिः पुरस्तात् वसुभिरिति वसुभिः
पुरस्तात् पातु पातु मनोजवाः मनोजवास्त्वा मनोजवा इति मनः जवाः त्वा पितृभिः पितृभिर्दक्षिणतः पितृभिरिति पितृभिः दक्षिणतः पातु पातु प्रचेताः प्रचेतास्त्वा प्रचेता इति प्रचेताः त्वा रुद्रैः रुद्रैः पश्चात् पश्चात् पातु पातु विश्वकर्मा विश्वकर्मा त्वा विश्वकर्मेति विश्वकर्मा आदित्यैः आदित्यैरुत्तरतः उत्तरतः पातु उत्तरत इत्युत्तरतः पातु सिगुंहेः सिगुंहेरसि असि सपत्नसाही सपत्नसाही स्वाहा सपत्नसाहीति सपत्नसाही स्वाहा सिगुंहेः सिगुंहेरसि असि सुप्रजावनिः सुप्रजावनिः स्वाहा सुप्रजावनिरिति सुप्रजावनिः स्वाहा सिगुंहेः सिगुंहेरसि असि राजस्पोषवनिः राजस्पोषवनिः स्वाहा राजस्पोषवनिरिति राजस्पोषवनिः स्वाहा सिगुंहेः सिगुंहेरसि अस्यादित्यवनिः आदित्यवनिः स्वाहा आदित्यवनिरित्यादित्यवनिः स्वाहा सिगुंहेः सिगुंहेरसि अस्या आवह वह देवान् देवान् देवयते देवयते यजमानाय देवयत इति देवयते यजमानाय स्वाहा स्वाहा भूतेभ्यः भूतेभ्यस्त्वा पा विश्वायुः विश्वायुरसि विश्वायुरिति विश्वा आयुः असि पृथिवीम् पृथिवीम् दृगम्हा दृगम्हा ध्रुवक्षित् ध्रुवक्षिदसि ध्रुवक्षिदिति ध्रुवक्षित् अस्यन्तरिक्षम् अन्तरिक्षम् दृगम्हा दृगम्हाच्युदक्षित् अच्युदक्षिदसि अच्युदक्षिदित्यच्युदक्षित् असि दिवम् दिवम् दृगम्हा दृगम्हाग्नेः अग्नेर्भस्म भस्मासि अस्यग्नेः अग्नेः पुरीशम् पुरीशमसि असीत्यसि युञ्जते मनः मन उत उत युञ्जते युञ्जते धियः धियो विप्राः विप्रा विप्रस्य विप्रस्य बृहतः बृहतो विपश्चितः विपश्चित इति विपश्चितः विहोत्राः होत्रा दधे दधे वयुनाविद् वयुनाविदेकः वयुनाविदिति वयुनाविद् एकलित् यन्मही मही देवस्य देवस्य सवितुः सवितुः परिष्टुतिः परिष्टुतिरिति परिष्टुतिः सुवाग्देव सुवागिति सुवाग् देवदुर्यान् दुर्यागुम् आवद देवश्रुतौ देवश्रुतौ देवेषु देवश्रुतामिति देवश्रुतौ देवेष्वा आघोषेधा घोषेधामा आनः नो वीरः वीरो जायताम् जायताम् कर्मण्यः कर्मण्योऽयम् यगुम् सर्वे सर्वे अनुजीवाम अनुजीवामयः अनुजीवामेत्यनुजीवाम यो बहूनामसत् असद्वशी वशीति वशी इदम् विष्णुः विष्णुर्वि विचक्रमे चक्रमे त्रेधा त्रेधानि निदधे न
पथे पदम् पदमिति पदम् समूढमस्य समूढमिति सम्मूढम् अस्य पागुंसुरे पागुंसुर इरावती इरावती धेनुमती इरावती इति इरावती धेनुमतीः धेनुमती धेनुमती भूतम् भूतगुम् सूयवसिनी सूयवसिनी मनवे सूयवसिनी इति सूयवसिनी मनवे यशस्ये यशस्ये इति यशस्ये यस्कभ्नाद् अस्कभ्नाद् रोदसी रोदसी विष्णुः रोदसी इति रोदसी विष्णुरेते एते दाधारा एते इत्येते दाधार पृथिवीम् पृथिवीमभितः अभितो मयूखैः मयूखैरिति मयूखैः प्राची प्राची इति प्राची प्रेतम् इदमध्वरम् अध्वरम् कल्पयन्ति कल्पयन्ति ऊर्ध्वम् कल्पयन्ति इति कल्पयन्ति ऊर्ध्वम् यज्ञम् नयतम् नयतम् मायीक्वरतम् एकवरतमत्र अत्र रमेधाम् रमेधाम् वर्ष्मन् वर्ष्मन् पृथिव्या दिवः दिवो वा विष्णो विष्णुत उत वा पृथिव्या महः महो वा विष्णो विष्णुत उत वा अन्तरिक्षात् अन्तरिक्षाद्धस्तौ हस्तौ प्रणस्व प्रणस्व बहुभिः बहुभिर्वसव्यैः बहुभिरिति बहुभिः वसव्यैः प्रयच्छ यच्छ दक्षिणात् दक्षिणादा उत सव्यात् सव्यादिति सव्यात् विष्णोर्नुकम् नुकम् वीर्याणि वीर्याणि प्रवोचम् ओचय्यः यः पार्थिवानि पार्थिवानि विममे विममे रजागुंसि विमम इति विममे रजागुंसि यः यो अस्कभायत् अस्कभायदुत्तरम् उत्तरगुंसधस्थम् उत्तरमित्युत्तरम् सधस्थम् विचक्रमाणः सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा विचक्रमाण इति विचक्रमाणः त्रेधोरुगायः उरुगायो विष्णोः उरुगाय इत्युरुगायः विष्णोरलाटम् ललाटमसि असि विष्णोः विष्णोः पृष्ठम् पृष्ठमसि असि विष्णोः विष्णोश्यप्त्रे श्यप्त्रे स्तः श्यप्त्रे इति श्यप्त्रे सो विष्णोः विष्णोः स्युः स्युरसि असि विष्णोः विष्णोर्ध्रुवम् ध्रुवमसि असि वैष्णवम् वैष्णवमसि असि विष्णवे विष्णवे त्वा त्वेदि त्वा प्रणश्व पाजः पाजः प्रसिद्धिम् प्रसिद्धिर्न प्रसिद्धिमिति प्रसिद्धिम् न पृथ्वीम् पृथ्वी याहि याहि राजा राजेव इवामवान् अमवागुम् इभेन अमवानित्यमवान् इभेनेतीभेन पृष्वीमनु अनुप्रसिद्धिम्
प्रसितिन्द्रोणानः प्रसितिमिति प्रासितिम् द्रोणानोऽस्ता अस्तासि असि विद्या विद्य रक्षसः रक्षसस्तपिष्ठैः तपिष्ठैरिति तपिष्ठैः परभ्रमासः भ्रमास आशुया आशुया पतन्ति पतन्त्यनु अनुस्पृश स्पृशधृषता पृषता शोषुजानः शोषुजान इति शोषुजानः तपोदस्यग्ने अग्ने जुह्वा जुह्वा पतङ्गान् पतङ्गानसन्दितः असन्दितो वि असन्दित इत्यसन्दितः विसृज सृज विश्वक विश्वकुल्काः कुल्का इत्युल्काः प्रतिस्पशः स्पशो विसृज सृज तूर्णितमः तूर्णितमो भव तूर्णितम इति तूर्णितमः भव वायुः वायुर्विशः विशो अस्याः अस्या अदब्धः अदब्ध इत्यदब्धः योनः नो दूरे दूरे अगजगुंसः अगजगुंसो यः अगजगुंस इत्यगजगुंसः यो अन्वी अन्त्यग्ने अग्ने मागिः मागिष्ठे ते व्यधिः व्यधिरा आदधर्षीत् दधर्षेदिति दधर्षेत् उदग्ने अग्ने तिष्ठ तिष्ठ प्रति प्रत्या आदनुष्व अनुष्वनि न्यमित्रान् अमित्रागुम् ओषधात् ओषधात् तिग्महेते तिग्महेत इति तिग्महेते यो नः नो अरादिम् अरादिनो समिधान समिधान चक्रे समिधाने विधान चक्रे नीचा नीचातम् तन्धक्षि दक्ष्यतसम् अदसन्न शुष्कम् शुष्कमिति शुष्कम् वोर्धो भव भव प्रति प्रतिविद्या विद्याधि अध्यस्मद् अस्मदाविः आविष्कृणस्व कृणस्व दैव्यानि दैव्यान्यग्ने अग्ने इत्यग्ने अवस्थिरा स्थिरा तनुहि तनुहि यातु जूनाम् यातु जूनाम् जामिम् जामिमजामिम् अजामिम् प्रमृणीः मृणीः शत्रून् शत्रूनिति शत्रून् सते ते जानाति जानाति सुमतिम् सुमतिम् यविष्ठा सुमतिमिति सुमतिम् यविष्ठयः य ईवते ब्रह्मणे ब्रह्मणे गावम् गावमैरत् ऐरदित्यैरत् विश्वान्यस्मै अस्मै सुदिनानि सुदिनानि रायः सुदिनानीति सुदिनानि रायो द्युम्नानि द्युम्नान्यर्यः अर्यो विदुरः दुरो अभिद्यौद् द्यौदिति द्यौद् सेदग्ने अस्तो अस्तो सुभगः सुभगः सुदानुः सुभग इति सुभगः सुदानुर्यः सुदानुरिति सुदानुः यस्त्वा नित्येन हविषा हविषायः य उक्थैः उक्थैरित्युक्थैः पिप्रेषति स्वे स्व आयुषे आयुषि दुरोणे दुरोणे विश्वा दुरोण इति दुरोणे विश्वे
अस्मै सुदिना सुदिना सा सुदिनेति सुदिना सा सद असदिष्टिः इष्टिरितिष्टिः अर्चामिते ते सुमतिम् सुमतिम् घोषे सुमतिमिति सुमतिम् घोष्यर्वाग् अर्वाक्षम् सन्ते ते भावाता भावाता जरतामियम् इयङ्गेः गीर्जयेः श्वश्वास्त्वा श्वश्वा इरिसो अश्वाः वासुरथाः सुरथा वर्जयेम सुरथा इरिसो रथाः वर्जयेमास्मे अस्मे क्षत्राणि अस्मे इत्यस्मे क्षत्राणि धारयेरनु अनुद्योन् द्योनिदिद्योन् इहत्वा वा भूरि भूर्या आचरेत् चरेदुप उपत्मन् त्वन्दोषावस्तः दोषावस्तर्ति दिवागुंसम् दोषावस्तरिति दोषावस्तः दिवागुंसमनु अनुद्योन् द्योनिदिद्योन् क्रीडन्तस्त्वा वा सुमनसः सुमनसः सपेम सुमनस इति सुमनसः सपेमाभिः अभिद्युम्ना द्युम्नादस्थिवागुंसः दस्थिवागुंसो जनानामिति जनानाम् यस्त्वा वा स्वश्वः स्वश्वः सुहिरण्यः स्वश्व इति सो अश्वः सुहिरण्यो अग्ने सुहिरण्य इति सो हिरण्यः अग्न उपयाति वसुमता उपयातीत्युपयाति वसुमता रथेन वसुमतेति वसुमता रथेन तस्य त्राता भवसि तस्य सखा सखायः यस्ते आदित्यमानुषग्जुजोषत् महोरुजामि बन्धुता वचोभिस्तत् वचोभिरिति वचः तन्माः मा पितुर्गोतमादनो अन्वियाय इयायेतीयाय त्वन्नः नो अस्य वचसश्चिगिद्धि होतः होतर्यविष्ठ सुक्रतो दमूनाः सुक्रतो इति सुक्रतो दमूना इति दमूनाः अस्वप्नजस्तरणयः अस्वप्नज इत्यस्वप्नजः तरणयः सुषेवाः सुषेवा अतन्द्रासः सुषेवा इति सुषेवाः अतन्द्रासो मृगाः अमृगा अश्रमिष्ठाः अश्रमिष्ठा इत्यश्रमिष्ठाः ते पायवः सद्धियञ्चः सद्धियञ्चो निषद्याग्ने निषद्येति सद्य अग्ने तव नः पान्तु पान्त्वमूर अमूरेत्यमूर ये पायवः पायवो मामधेयन्ते ते अग्ने पश्यन्तः पश्यन्तो अन्धम् दुरितादरक्षन् इदाद् अलक्षन्नित्यरक्षन्
विश्ववेदाः सुकृत इति सुकृतः विश्ववेदा लिप्सन्तः विश्ववेदा इति विश्ववेदाः लिप्सन्त इति यद्रिभवः रिभवो नाह हदेभुः देभुरिति देभुः त्वया वयम् वयगुं सधन्यः सधन्यस्तोताः सधन्य इति सधन्यः त्वोतास्तव तव प्रणीति प्रणीत्यश्याम प्रणीतेति प्राणीति अश्याम वाजान् वाजानिति वाजान् उभाशगुंसाः शगुंसा सूदय सूदय सत्यदाते सत्यदाते नुष्ठुया सत्यदात इति सत्यदाते अनुष्ठुया कृणुहि कृणुह्यक्रयाण अक्रयाणेत्यक्रयाण अयाते ते अग्ने अग्ने समिधा समिधा विधेम समिधेति संविधा विधेम प्रति प्रतिस्तोमम् स्तोमगं शस्यमानं गृभाय गृभायेति गृभाय दहाशसः अशसो रक्षसः रक्षसः पाहि पाह्यस्मान् अस्मान् द्रुहः द्रुहो निजः निजो मित्रमः मित्रमहो अवद्यात् मित्रमः इति मित्रमः अवद्यादित्यवद्यात् रक्षोहणम् वाजिनम् रक्षोहणमिति रक्षोहणम् वाजिनवा आदिघर्मि द्विघर्मि मित्रम् मित्रम् प्रतिष्ठम् उपयामि यामि शर्म शर्मेति शर्म शिशानो अग्निः अग्निः क्रतुभिः क्रतुभिः समिद्धः क्रतुभिरिति क्रतुभिः समिद्धः सः समिद्ध इति समिद्धः सनः नो दिवाः दिवासः सरिषः रिषः पादो पादुरक्तम् रक्तमिति रक्तम् विज्योतिषा ज्योतिषा बृहदा भाति भात्यग्निः अग्निराविः आविर्विश्वानि विश्वानि कृणुते कृणुते महित्वा महित्वेति महित्वा प्रादेवेः अदेवेर्मायाः मायाः सहते दुरेवाः दुरेवाः शिशीते दुरेवा ययुः एवाः शिशीते शृङ्गे शृङ्गे रक्षसे शृङ्गे शृङ्गे रक्षसे विनिक्षे विनिक्ष इति विनिक्षे उत स्वानासः स्वानासो दिवि दिविशन्तो सन्ध्वग्नेः अग्नेस्तिग्मायुधाः तिग्मायुधा रक्षसे तिग्मायुधा इति तिग्मा आयुधाः रक्षसे हन्त वै हन्त वा उवेद्यो मदेशिरे चिदस्य अस्य प्ररुजन्ति रुजन्ति भामाः भामान न वरन्ते वरन्ते परिबाधः परिबाधो अदेवेः परिबाध इति परिबाधः अदेवेरित्यदेवी ॐ श्रियः कान्ताय कल्याणनिधये निधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ